पूजयामि। दानप्रदारुजाय नमः, हस्ते पूजयामि। उन्नतस्कन्धाय नमः, भुजं पूजयामि। अमृतवक्ताय नमः, वक्तं पूजयामि। चैमकनाथाय नमः, नासिकं पूजयामि। पल्लवादराय नमः, अदरं पूजयामि। पुण्डरेक्षकार्मुकगुरुवे नमः, भूयुग्मं पूजयामि। करुणा कटाक्ष वीक्षणाय नमः, नेत्रौ पूजयामि। मकरन्दकर्णाय नमः, कर्णौ पूजयामि। ब्रह्मतेजस्वरूपाय नमः, मुखं पूजयामि। कुललाटाय नमः, ललाटं पूजयामि। केशकुञ्चित मूर्धजाय नमः, केलवनौ पूजयामि। सुकृत शिरष्काय नमः, शिरं पूजयामि। सर्वात्मने नमः, सर्वाङ्गानि पूजयामि। नानाविध परिमलपुष्पपुष्पाणि समर्पयामि। दिव्यदर्शिताय नमः, बिल्वपत्रं समर्पयामि। बृन्दारकवन्दिताय नमः, तुलसीदलं समर्पयामि। धरणीरक्षणतत्पराय नमः, बकुलपुष्पं समर्पयामि। भूरि विभवाय नमः, पुन्नागपुष्पं समर्पयामि। विश्वज्जनकारणाय नमः, केतकीपुष्पं समर्पयामि। पिपीलकानि ब्रह्म पर्यन्ताय नमः, चामन्तिकपुष्पं समर्पयामि। सुप्रभावाय नमः, चम्पकपुष्पं समर्पयामि। सुप्रसन्नाय नमः, पाटलीपुष्पं समर्पयामि। अनन्यभक्तिप्रदाय नमः, शतपत्रपुष्पं समर्पयामि। अनन्त सद्गुरवे नमः, जाजीपुष्पं समर्पयामि। मोहबन्धरहिताय नमः, करवीरपुष्पं समर्पयामि। मुकुन्दप्रियाय नमः, मुकुन्दप्रियाय नमः, रसालपुष्पं समर्पयामि। प्रकृतिपुरुष विलक्षणाय नमः, मालतीपुष्पं समर्पयामि। नित्यानन्दाय नमः, कल्वरपुष्पं समर्पयामि। आत्मज्योतिनिलयाय नमः, अतसीपुष्पं समर्पयामि। नादबिन्दुकलातीताय नमः, पारिजातपुष्पं समर्पयामि। सर्वभूतदयनिलयाय नमः, अशोकपुष्पं समर्पयामि। मण्डलत्रयतीताय नमः, नीलोत्पलपुष्पं समर्पयामि। अनन्तसद्गुरुमूर्तये नमः, मल्लिकपुष्पं समर्पयामि। अचञ्चलदर्शिताय नमः, मालतीपुष्पं समर्पयामि। त्रिकुण्डदर्शिताय नमः, सम्पङ्गिपुष्पं समर्पयामि। जय अनंत सद्गुरु ब्रह्म महाराज की जय।